श्री श्रीदत्तात्रेयस्तोत्रं श्रीगणेशाय नमः श्री गुरुवे नमः ध्यानम् जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे अस्य श्रीदत्तात्रेयस्तोत्रमन्त्रस्य भगवान्नारदऋषिः अनुष्टुप् छन्दः श्रीदत्तपरमात्मा देवता श्रीदत्तप्रीत्यर्थे जपे विनियोगः जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोऽस्तुते जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरदयामूर्ते दत्तात्रेय नमोस्तु ते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेय नमोऽस्तु ते नामगोत्रविवर्जित पञ्चभूतैकदीप्ताय दत्तात्रेय नमोऽस्तु ते यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय यद्न्य च यज्ञप्रियाय सिद्धाय दत्तात्रेय नमोऽस्तु आदौ ब्रह्मा तथा मध्ये विष्णुरन्ते सदा शिवः मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रियजितज्ञाय दत्तात्रेय नमोऽस्तु ते दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रह्म दत्तात्रेय नमोस्तुते जम्बूदवीपे महाक्षेत्रे माता पुरनिवासिने मातापुरवासी जयम सता देवत्तात्रेय नमोस्त भिक्षाट्टनम गृह ग्रा पात्र हेमंकस्वादमी भिक्षा, हे भिक्षा दत्तात्रेय नमोस्तुते ब्रह्मज्ञानमी मुद्रा वस्त्रे वस्त्रेकाशभूतले प्रज्ञानघनबोधाय दत्तात्रेय नमोऽस्तु ते अवधूतसदानन्द परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय नमोऽस्तु ते सत्यरूप सदाचार सत्यधर्मपरायण सत्याश्रयपरोक्षाय दत्तात्रेय नमोऽस्तु ते शूलहस्तगदापाने वनमाला सुकंधर यज्ञसूत्रधरं ब्रह्मन् दत्तात्रेय नमोऽस्तु ते क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्र दत्तात्रेय नमोऽस्तु ते दत्तविद्याढ्यलक्ष्मीश दत्तस्वात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रेय नमोस्तुते ते शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापं शमं याति दत्तात्रेय नमोस्तु ते इदं स्तोत्रं महद्दिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेयप्रसादाच्च नारदेन प्रकीर्तितम् इति श्रीदत्तात्रियस्तोत्रं सम्पूर्णं श्रीगुरुदेवदत्तार्पणमस्तु